ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अत्र यत्र विज्ञानवान् अथवा यथा विज्ञानवान् मायावी निरुपादानः। अत्र उपादानं किम् इति आक्षेपः आसीत्। आक्षेपः प्रश्न ननु सोपादानः तक्षादिः प्रासादादीन् सृजति इति युक्तम्। तत्र आक्षेपं पठामि। पूर्वपक्षिणः आक्षेपं निरुपादानस्तु आत्मा कथं लोकान् सृजति इति सर्वत्र सर्वेषाम् अयम् आक्षेपः। उपादानरहितः परमात्मा कथं सृजति? निरुपादानः परमात्मा नैष दोषः। यतोहि आत्मभूत उपादानं परमात्मनः सकाशात् पृथक् न भवति। उपादानमपि आत्मन्येव प्रतीयते। आत्मन्येव प्रतीयते इत्यत्र पश्चात् आत्मस्वरूपे नास्ति, जगद्दृष्ट्या अस्ति इति सर्वत्र अद्वैते उच्यते। उपादानम् अथवा अव्यक्तम् अथवा प्रकृति अथवा माया इति यदुच्यते तत् इन्द्रजालिकस्य शक्त्या तुल्यते। ऐन्द्रजालिकस्य या शक्तिः तथा एवं तस्मात् आत्मभूतनामरूपोपादानः सन् नामरूपे एव जगतः उपादाने भवतः तन्नामरूपं कुत्र अस्ति, कथं वर्तते? कुत्र अस्ति? ब्रह्मण्येव वर्तते। ब्रह्मण्येव अस्ति चेत् ब्रह्मणस्वरूपं वा ब्रह्मणो पृथक् वा? ब्रह्मणि वर्तते इत्युक्ते ब्रह्मणः पृथक् स्थित्वा ब्रह्म अधीनो भवति। अस्मिन् विषये प्रकृतेः अथवा उपादानकारणस्य ब्रह्मणा को सम्बन्धः? अस्मिन् विषये एव मतभेदः अस्ति सर्वत्र। अद्वैतविशिष्टाद्वैतद्वैत्यादि ये विविधसिद्धान्ताः सन्ति वेदान्तस्य, विविधसिद्धान्तेषु कुत्र भेदः इत्युक्ते प्रधानतया अत्रैव भेदः। कुत्र? ईश्वरः सगुणो वा निर्गुणो वा? ಅಂದರೆ ये निर्गुणत्वम् अंगीकुर्वन्ति सगुणत्वमपि तस्मिन्नेव वर्तते, किन्तु तस्यैव निर्गुणत्वं कश्चन उपरितन स्वरूपम् इति। तस्यैव पररूपम् अपररूपम् इति। ब्रह्मणः एव पररूपम् अपररूपं, निर्गुणं पररूपं सगुणम् अपररूपम् इति अद्वैतिनो मन्यन्ते। अन्ये निर्गुणश्चेत् सगुणं तेन न युज्यते इति तस्य विरोधमाशङ्क्य। सगुणनिर्गुणयोः विरोधमाशङ्क्य सगुणत्वमेव अङ्गीकुर्वन्ति, निर्गुणत्वं नास्त्येव इति मन्यन्ते। यत्र उपनिषत्सु सर्वगुणनिषेधकवाक्यानि दृश्यन्ते तेषाम् अर्थस्तु दुर्गुणनिषेधः एव। तत्र सर्वगुणनिषेधो नास्ति, दुर्गुणनिषेधः एव अस्ति, सर्वगुणनिषेधो नास्ति इति ते मन्यन्ते। ईश्वरविषये पुनः प्रकृतिविषये मायाविषये उपादानकारणम् अपेक्षितम्। जगतः उपादानकारणम् अपेक्षितम् इति सर्वैरपि अङ्गीक्रियते, किन्तु तत् उपादानकारणस्य ब्रह्मणा कीदृशः सम्बन्धः? उपादानकारणं परमात्मनः सकाशात् पृथक् स्थित्वा परमात्मा अधीनः सन् जगत् सृजति। परमात्मनः अधीनतया शृणोषि किं केಳಿಸ್ತಾ ಇದೆ? ಅಂದರೆ परमात्मनः अधीनः सन् जगत् सृजति। कीदृशः? सा प्रकृतिः सा तदुपादानकारणं कीदृशम् इति इत्यस्मिन् विषये पुनरपि मतभेदो अस्ति। विषयस्य सूक्ष्मत्वात् अस्मिन् विषये मतभेदसंभावना सहजा। द्वैतिनो मन्यन्ते पृथगेव स्थित्वा ईश्वराधीनो भवति। विशिष्टाद्वैतिनः द्वैतिनां
ಪಕ್ಷಂ ಕುತೋ ನಾಂಗೀಕುರ್ವಂತಿ ದ್ವೈತಿನಾಂ ಪಕ್ಷಂ ದ್ವೈತಿನಾಂ ಪಕ್ಷಃ ಕಃ ಪ್ರಕೃತಿ ಸರ್ವತಾ ಸ್ವತಂತ್ರೋ ಭೂತ್ವಾ ಸರ್ವತಾ ಸ್ವತಂತ್ರ ಭೂತ್ವಾ ಈಶ್ವರಾಧೀನ ತಿಷ್ಠತಿ ಈಶ್ವರಃ ಏವ ತಾಂ ಪ್ರಕೃತಿಂ ವಿಪರಿಣಮಯ್ಯ ಜಗದ್ರೂಪೇಣ ಸೃಜತಿ ಇತಿ. ಅತ್ರ ವಿಶಿಷ್ಟಾದ್ವೈತಿನಃ ದ್ವೈತಿನಾಮೇವ ಪ್ರಕೃತೇಃ ಸ್ವತಂತ್ರಸತ್ತಾಂ ಕುತೋ ನಾಂಗೀಕುರ್ವಂತಿ. ಪ್ರಕೃತೇಃ ಅಥವಾ ಉಪಾದಾನಕಾರಣಸ್ಯ ಸ್ವತಂತ್ರಸತ್ತಾ ಅಸ್ತಿ ಚೇತ್ ಪರಮಾತ್ಮನಃ स्वातन्त्र्यलोपो भवति, स्वातन्त्र्यस्य विघातो भवति, स्वातन्त्र्यविघातः. अत एव परमात्मनः सर्वस्वातन्त्र्यरक्षणाय प्रकृतेः स्वतन्त्रसत्तां निराकृत्य यद्यपि माध्वादद्वैतिनोपि सत्ता स्वतन्त्रा भवति, व्यापारे ईश्वराधीनत्वम् अङ्गीकुर्वन्ति. तावन्मात्रेण ईश्वरस्य स्वातन्त्र्यं सर्ववशित्वं सर्वं स्ववशे स्थापनं सर्वाधिपत्यम् ईश्वरस्य स्वातन्त्र्यं सर्वाधिपत्यं न सिद्ध्यति इति मत्वा विशिष्टाद्वैतिनो एवं मन्यन्ते. ईश्वरस्य सर्वाधिपत्यरक्षणाय सर्वाधिपत्यरक्षणाय प्रकृतेः अथवा उपादानकारणस्य स्वतन्त्रसत्ता नाङ्गीकर्तव्या, सत्तापि ईश्वराधीना एव. अत्र मतभेदः द्वैतिनोः विशिष्टाद्वैतिनोर्मध्ये. तस्य सर्वथा स्वतन्त्रसत्तैव अङ्गीक्रियते चेत् ईश्वरस्य सर्वाधिपत्यं न युज्यते. सर्वाधिपत्यस्य लोपप्रसङ्गः, तस्य लोपः, तस्य विघातः प्रसज्यते. अत एव तद्रक्षणाय तस्य सिद्धये, सर्वाधिपत्यसिद्धये ते अङ्गीकुर्वन्ति प्रकृतेः सत्तापि ईश्वरस्य अङ्गभूता एव. अद्वैतिनो किञ्चिदपि इतोपि किञ्चित् अग्रे गत्वा मन्यन्ते यदि स्वतन्त्रा भवेत् अथवा ईश्वरस्य अङ्गभूता भवेत्, यथा कथञ्चित् तस्य सत्ता अस्ति चेदेव ईश्वरस्य आधिपत्यस्य विघातो भवति, आधिपत्यस्य भङ्गो भवति. सर्वाधिपत्यरक्षणाय प्रकृतिः अध्यस्था एव भवितुमर्हति, कल्पिता एव भवितुमर्हति. कल्पिता अध्यस्था इत्युक्ते स्वदृष्ट्या नास्ति, व्यवहारदृष्ट्या अस्ति. अत्र दृष्टिद्वयं क्रियते, लेवल् द्वयं क्रियते. लेवल् इत्युक्ते स्तरः, व्यावहारिकस्तरः, पारमार्थिकस्तरः इति. जगत्सर्जनार्थं जगद्व्यवहारार्थम् एकस्तरः, स्वस्वरूपे यत्र जगत् जगद्व्यापारः सर्वमपि नास्ति. एवम् एतत् द्वयं तत्र नास्ति, अन्येषु नास्ति. पारमार्थिकं व्यावहारिकम् इति दृष्टिद्वयं, दृष्टिभेदः यथा अद्वैतिषु क्रियते तथा तैर्न क्रियते. अयं मुख्यांशः. सगुणं निर्गुणम् इति अस्मिन् विषये एव सामान्येन वादविवादं कुर्वन्ति. सगुणं वा निर्गुणं वा, एकत्वं वा अनेकत्वं वा, जीवब्रह्मण एकत्वं वा अनेकत्वं वा, एतस्मिन् विषये एव विशेषेण वादं कुर्वन्ति. अत्र तु अस्माभिस्तु प्रधानतया एतस्मिन् ये द्वे विषये, व्यावहारिकदृष्टि, पारमार्थिकदृष्टि इति अद्वैतिषु अस्ति. अयं दृष्टिभेदः कदाचित् तैः न परिगणितः. किमुच्यते, दृष्टिपातः न कृतः तैरिति भाति. They have not taken it seriously.
गम्भीरतया अयं विषयं गृहीत्वा विचारो न कृतः तैः अस्मज्जनैरपि न प्रतिपादितः। व्यावहारिकदृष्टि पारमार्थिकदृष्टि दृष्टिभेदः। प्रकृतेरपि प्रकृति ब्रह्मण्येव वर्तते किन्तु ब्रह्मदृष्ट्या न वर्तते। अयं को अर्थः? प्रकृतिः अथवा उपादानकारणं ब्रह्मतः पृथक् न भवति किन्तु ब्रह्मणि न भवति। एतद्वयं विरोधमिव भाति। अयं सूक्ष्मविषयः अद्वैतिनां मुख्यविषयः। प्रकृतिर्ब्रह्मण्येव भवति किन्तु ब्रह्मस्वरूपे ब्रह्मण्येव तिष्ठन् ब्रह्मस्वरूपं न स्पृशति एवं वक्तव्यं। ब्रह्मण्येव स्थित्वा ब्रह्मस्वरूपं न स्पृशति किन्तु ब्रह्मण्येव तिष्ठति, ब्रह्मणः पृथक् न तिष्ठति। ब्रह्मण्येव स्थित्वा ब्रह्मस्वरूपं न स्पृशति, एतावदेव उच्यते। अयं विषयः सम्यक् प्रतिपादनीयः, सम्यक् प्रस्तोतव्यः, प्रेजेंटेशन्। यथा सम्यक् प्रस्तूयते तथा अवगमः स्पष्टो भवति। अन्येभ्यः अस्मत् पूर्वपक्षिभ्यः अस्मत् प्रतिवादिभ्यः अयं पक्षः स्पष्टतया प्रतिपादनीयः। ते मन्यन्ते प्रकृतिर्नास्ति नास्ति इति न वदामः, तर्हि ब्रह्मण्येव अस्ति, अस्तु ब्रह्मणि, किन्तु ब्रह्मस्वरूपं न स्पृशति। ब्रह्मण्येव स्थित्वा ब्रह्मस्वरूपं न स्पृशति। तथैव गुणाः अपि, परमात्मा सगुणो न वा निर्गुणो वा, सगुणोपि अस्ति निर्गुणोपि अस्ति, कथं विरुद्धमुच्यते? विरुद्धं नोच्यते। गुणाः ब्रह्मण्येव सन्ति, ब्रह्मणः पृथक् न सन्ति, ब्रह्मण्येव सन्ति। सर्वजगद्व्यवहारे गुणाः सन्ति, किन्तु ते गुणाः ब्रह्मस्वरूपं न स्पृशन्ति, ब्रह्मस्वरूपं न स्पृशन्त्यः ब्रह्ममात्रेण तिष्ठन्ति। पश्य, यथा आभरणस्य आभरण आकारः, पश्य, आभरण आकारः सुवर्णे एव वर्तते किन्तु सुवर्णस्वरूपं न स्पृशति। सुवर्णे एव वर्तते, सुवर्णात् अतिरिक्तं न भवति। अथवा घटाकारः, घटाकारः मृत्तिकायां भवति न वा? अद्वैतिनाम् अयम् अतिमुख्यविषयः। अद्वैतस्य अवगमाय अयम् अतिमुख्यविषयः। सी घटाकारः मृत्तिकायामेव वर्तते, मृदः पृथक् न भवति। मृदं विहाय स्वतन्त्रतया नास्त्येव, मृदि एव वर्तते। मृदि एव वर्तते इत्युक्ते मृत् स्वरूपेण संसृष्टः किम् इत्युक्ते स्वरूपं न स्पृशति। मृत् स्वरूपस्पर्शो नाम कः? स्वरूपं न स्पृशति इत्युक्ते को अर्थः? स्पृशति इत्युक्ते को अर्थः? चैतन्यं यथा आत्मनः स्वरूपं, चैतन्यं यथा आत्मनः स्वरूपं तथा गुणाः तथा न भवन्ति इत्येव उच्यते। चैतन्यं यथा आत्मनः स्वरूपम्, आनन्दः यथा आत्मनः स्वरूपं तथा गुणाः न भवन्ति। गुणानां सापेक्षत्वात् तस्य ब्रह्मणस्वरूपमेव व्यवहारदृष्ट्या गुणत्वेन वर्ण्यते। ब्रह्मणः स्वरूपमेव व्यवहारदृष्ट्या गुणत्वेन वर्ण्यते, किन्तु स्वरूपे गुणगुणिभावो न भवति। स्वरूपमित्युक्ते सदा तैर्गुणैः न तिष्ठति, केनचित् अंशेनैव ते गुणाः तिष्ठन्ति। अदे किमपि अपेक्षया गुणाः तिष्ठन्ति, निरपेक्षश्च चैतन्यं भवति, तावदेव उच्यते। निरपेक्षमित्युक्ते नाट् ए रिलेटिव्, इट् जस्ट् तस्य स्वरूपमेव। सापेक्षमित्युक्ते किञ्चिदपेक्ष, यत्किञ्चिदपेक्षगुणाः दृश्यन्ते। यत्किञ्चिदपेक्ष मीन्स् यू टेक् ए गिवन् स्टाण्ड् पायिण्ट्, देन् रेलेवेण्ट् टु दट् स्टाण्ड् पायिण्ट्, तत् सापेक्षं। यत्किमपि गृहीत्वा तदपेक्षैव गुणाः भवन्ति। आपेक्षिकत्वं सापेक्षिकत्वं गुणानां, गुणराहित्यं तु स्वतः एकः, अपेक्षता एकः।
अपेक्षा निरपेक्षा एतावदेव उच्यते. गुणाः न सन्ति इति नोच्यते अस्माभिः. ಅವರು ಹೇಳ್ತಾರೆ ವಯಂ ನಿರ್ಗುಣಂ ಅಂಗೀಕುರ್ಮಃ. अस्मासु अद्वैतिषु केचन एवम् अत्युत्साहेन वदन्ति ओ वयं सगुणं नाङ्गीकुर्मः, वयं निर्गुणमेव अङ्गीकुर्मः. सगुणं तु द्वैतिनो अङ्गीकुर्वन्ति. विशिष्टाद्वैतिनः द्वैतिनः परमात्मानं सगुणं मन्यन्ते. ओ वयं तु निर्गुणवादिनः सगुणं मिथ्या इति वदन्ति. एतदेव निमित्तीकृत्य ते निन्दन्ति. अहो परमात्मनां गुणान् एव मिथ्या वदति, एते नास्तिकाः इति. मिथ्या इति न वदामः, सापेक्षा इति वदामः. मिथ्या इत्युक्ते न सन्ति इति ते मन्यन्ते. न सन्ति इति न, सापेक्षमुच्यते. सापेक्षमुच्यते. निरपेक्षं तु सन्मात्रं चिन्मात्रम् आनन्दस्वरूपं. सत् चित् आनन्द एतत्त्रयमेव निरपेक्षं. तस्य अस्तित्वं निरपेक्षम्. अस्तित्वं देशगतं वा कालगतं वा कस्यचित् रूपगतं वा नास्ति. तस्य सतत्वम् अस्तित्वं तु सर्वस्वतन्त्रम्. इट इज नॉट ए रिलेटिव टू समथिंग, इट इज नॉट ए कॉन्टेक्स्चुअल, इट इज नॉट रिलेटिव टू समथिंग. न तो प्रसंगागतः न तो सापेक्षः. सत्तास्वरूपं परमात्मनः सत्तास्वरूपं न सापेक्षः न प्रसंगागतः. स्वरूपमात्रं. स्वरूपमात्रम् इत्युक्ते तत् निरपेक्षं तत् सर्वासु अवस्थासु अस्ति इति. सर्वेषु प्रसंगेषु अस्ति. इट इज नॉट रिलेटिव बिकॉज रिलेटिव टू समथिंग अल्ल. in all context, in all situation, सर्व प्रसंगेषु सर्व परिस्थितिषु सर्वदा अस्ति. andre it is not related to something, whether related to this or something else. In all context it is same. In all context it is same. Then we say that is sanmatram. Nirgunam nochyate, sanmatram uchyate, चिन्मात्रम उच्यते, आनंद स्वरूपम उच्यते. सच्चित आनंदम तो निर्विशेषम. निर्विशेषम निरपेक्षम. ते मन्यन्ते सर्वथा शून्यम. शून्यम न मन्यामः. सत्ता स्वरूपम अस्ति, चित् स्वरूपम अस्ति, आनंद रूपम अस्ति. सच्चित् आनंदं तु अद्वैतिभिः सर्वदा अंगीक्रियते. सच्चित् आनंदमेव नास्ति इति नोच्यते. ते गुणाः न सन्ति तो स्वरूपं भवति इति वदामः. गुणस्य स्वरूपयोः को भेदः? गुणः इज अ सिचुएशनल, इज अ रिलेटिव टू सम कॉन्टेक्स्ट. सापेक्षो भवति, गुणः सापेक्षो भवति. स्वरूपं तु निरपेक्षो भवति, तावदेव उच्यते. वित् रेफरेन्स् टू समथिंग किमपि अपेक्ष गुणो भवति. तत्र अपेक्षैव नास्ति, स्वयं तिष्ठति. तत्तु स्वतः सिद्धत्वं. सन्मात्रस्य चिन्मात्रस्य सत् चित् आनन्दस्य स्वरूपत्वम् उच्यते. सत् चित् आनन्दानां गुणत्वं कुतो नोच्यते? सदपि गुणो भवेत्. सन्मात्रं गुणो भवेत्, चिन्मात्रम् आनन्दत्वं. गुणः एव. एते त्रयम्, एते गुणाः एव भवेयुः. कुतः गुणा न भवन्ति? स्वरूपमिति उच्यते. कुतः इति चेत् सत् चितोर्भेदो नास्ति. सच्चितोर्भेदो नास्ति. सदैव चित्, चित्तेव सत्. सच्चितोर् यथा भेदो नास्ति तथा आनन्दस्यापि भेदो नास्ति. सदैव आनन्दः, आनन्दः एव सत्. चित्तेव आनन्दः, आनन्द एव चित्. सत् चित् आनन्दः, एते त्रयो गुणाः न सन्ति. एतत् त्रयः किमुच्यते? वाङ्मात्रेण उच्यन्ते. शब्दमात्रभेदः, स्वरूपे एकत्वमेव अस्ति. कथनभेदः, वचनभेदः, कथनभेदः. किन्तु यदस्ति सद्विहाय चित्वा चिद्विहाय सन्वा नास्ति. सत् इज नॉट वन आस्पेक्ट एंड चित् इज नॉट एन अनदर आस्पेक्ट. सत् इति अंशः, चित् इति अन्यो अंशः, आनन्दस्ते अन्यो अंशः इति अंशभेदो नास्ति.
सी चिन्नास्ति यत् सन्न भवति, सन्नास्ति यत् चिद्रूपेण न भवति। अस्तित्वं चिद्रूपं विहाय अस्तित्वं नास्ति, अस्तित्वं विहाय चिद्रूपं नास्ति। चिद्रूपः एकः अंशः, सद्रूपः यथा हस्तः एकः अवयवः, पुनः पादः अन्योपि अवयवः, तथा नास्ति। अथवा हस्तः व्यापक अवयवः, अङ्गुली तस्यैव अंशः इति। सी अङ्गुली हस्तयोर्भेदो अस्ति न वा? हस्तः सर्वव्यापकः, अङ्गुली तस्य अंशो भवति, तस्य निखिलहस्तं न व्याप्नोति। अङ्गुली निखिलमपि हस्तं न व्याप्नोति। अङ्गुली हस्ते एकदेशे तिष्ठति, हस्तस्य एकदेशे अङ्गुली तिष्ठति। अङ्गुली यद्यपि हस्तात् पृथक् न भवति, अङ्गुली यद्यपि हस्तात् पृथक् न तिष्ठति, किन्तु हस्तस्य सर्वांशेन सर्वभागेषु न तिष्ठति। हस्तस्य सर्वांशेन सर्वभागेषु न तिष्ठति, तस्य एकदेशे एव तिष्ठति। अत्र तदा स अवयवः उच्यते, गुणः उच्यते। अवयवः, गुणः, अंशः, गुणः, क्रिया। अवयवः एकदेशो भवति, अंशः अवयवः अंशः एक एव, पर्याय एव। अवयवः अंशः एकदेशो भवति, गुणोऽपि सापेक्षो भवति, क्रियापि सापेक्षो भवति। सापेक्ष इत्युक्ते एकदेशः, सापेक्ष इत्युक्ते एकदेशः। किन्तु चैतन्यं सन्मात्रं, चित् सत्तु यावत् पर्यन्तं सद्भवति तावत् पर्यन्तं चित् भवति। चित्तु सद्रूपस्य एकदेशो न भवति। चित्स्वरूपं चैतन्यं सन्मात्रे एकदेशे सन्मात्रं, एकदेशे चिन्मात्रं तथा न भवति। अथवा सद्रूपं व्यापकं, चित् तस्य अंशः इति न भवति। अथवा चित्तेव तस्य अंशः, तस्य स्वरूपं, सद्रूपं तु तस्य एकदेशः इति न भवति। यावन्तं चिदस्ति, यावत् चिदस्ति तावत् सदस्ति, यावत् चित् तावत् सत्, यावत् सत् तावत् चित्। तदा तस्य गुणभेदो कथं भवति? तत्र अङ्गुली हस्तयोर्भेदः अवगन्तुं शक्यते। अङ्गुली हस्तयोः भेदः अवगन्तुं शक्यते। कथम्? अङ्गुली हस्तस्य एकदेशः, अङ्गुली हस्तस्य एकदेशे भवति। हस्तस्तु सर्वव्यापकः, सार्वदेशिकः। हस्तः सार्वदेशिको भवति। अङ्गुलीः अपि आत्मनि अन्तर्भावयति, सर्वाः अपि अङ्गुलीः आत्मनि अन्तर्भावयति। सर्वाः अपि अङ्गुली आत्मन्यन्तर्भाव्य सार्वदेशिको भवति। सार्वदेशिक इत्युक्ते सर्वव्यापक इत्येव अर्थः। अङ्गुली तस्य एकदेशीया भवति। किन्तु चैतन्यसतोः चित्सतोः को सम्बन्धः? कस्सम्बन्धः? को भेदः? चित्तस्य एकस्मिन् अंशे चित् भवति, अन्यस्मिन् अंशे सत् भवति। अथवा सत् व्यापको भवति, चित् तस्य एकदेशो भवति। न, एवं न शक्यते वक्तुम्। यावत् चित् भवति तावत् सत्, यावत् सत् तावत् सत्। तर्हि तयोः भेदः कथम् अवगम्यते? शब्दमात्रभेदः। अस्तु, सत्यं, शब्दमात्रभेदः। एकदेशो न भवति। इट् इस् नाट् वन् अंशः, इट् इस् नाट् एक गुणः, इट् इस् नाट् क्रियामात्र। यथा मनुष्यस्य मुद्रा भवन्ति। मुद्रा इत्युक्ते किमुच्यते? नृत्यभङ्गयः, भङ्गाः। मुद्रा इत्युक्ते उत्थानावस्था, अथवा उपविशति, आस्ते,
अथवा शेते शयनावस्थायां स एव देहो भवति किन्तु देहः अन्याकारे भवति। शयनरूपम् उपवेशनरूपं पुनः उत्थानरूपं प्रसारितहस्तपादः अथवा सङ्कुचितहस्तपादः। सङ्कुचितहस्तपादः प्रसारितहस्तपादः यद्यपि शरीरमात्रे भेदो नास्ति किन्तु आकारे भेदो अस्ति। एवं किल, आकारे भेदो अस्ति, तादृशोपि भेदो नास्ति। आकारभेदश्चेत् अत्र पश्य, उत्थानावस्था, उत्थान इत्युक्ते स्थान, अवस्थानम्, अवस्थानम् इत्युक्ते स्टाण्डिङ्ग् ओन्लि। आसनं शयनम्, आसन शयन अथवा चलनं, चलन आसन शयन इत्यादि शरीरस्य विविध अवस्थाः विविध अवस्थानां परस्परभेदो अस्ति न वा? अस्ति। कथम् अस्ति? एकस्याम् अवस्थायाम् अन्य अवस्था न अन्तर्भवति। कदाचित् अन्तर्भवति चेत् एकदेशो भवति, कदाचित् एकदेशो भवति, कदाचित् एकस्याम् अवस्थायाम् अन्यावस्था नान्तर्भवति, अन्यावस्था तस्मात् बाह्यः एव भवति। किन्तु तथा सत् अण्ड् चित्, यदा सत् भवति तदा चित् न भवति इति वक्तुं शक्यते किम्? यदा चित् अस्ति सदा सत् न भवति। चित् अनन्तरं सत्, सत् अनन्तरं चित् इति क्रमो नास्ति, क्रमो नास्ति। सत् अनन्तरं चित्, चित् अनन्तरम् इति अन्ते उभयमपि युगपदेव भवतः। युगपद् अस्ति इत्युक्ते एकदेशः वक्तव्यः। एकस्मिन् अंशे चित्, अन्यस्मिन् अंशे सत्, अंशभेदोऽपि नास्ति। यावत् सदस्ति तावत् चित्, यावत् चिदस्ति तावत् सत्। भेदः अत्र चित् अत्र सत् इति भेदः कथम् अवगन्तुं शक्यते? भेदार्थं किमपि अपेक्षा क्रियते, अपेक्षा कुरु, अपेक्षयापि भेदो नास्ति, अपेक्षयापि भेदो नास्ति। अत एव निरपेक्षः, सद्रूपत्वं निरपेक्षः, तदेव चिद्रूपत्वं। यत् सत् शब्देन उच्यते तदेव चित्तपि आयाति। यदा सत् इति वदामि चित् आगतमेव। कुतः? अस्तित्वं चैतन्यरूपेणैव अस्तित्वं। चैतन्यं कदाचिदपि चैतन्यस्य पुनरपि उभयविधता अस्ति किं? कदाचित् अस्तित्वचैतन्यं, कदाचित् नास्तित्वचैतन्यं। चैतन्यस्य द्विविध अवस्थाः न सन्ति, कदा अस्तित्वरूपचैतन्यं, कदा नास्तित्वरूपचैतन्यं। आभरणस्य आकारो भवति कदाचित्, कदाचित् तस्य जन्मनः पूर्वम् अव्यक्तं भवति आभरणं। जले तरङ्गः अथवा सुवर्णे आभरणं वा, अधुना दृश्यमानस्थितिः अनन्तरम् अव्यक्तस्थितिः। तत्र व्यक्त अव्यक्त इति उभय अवस्थाः सन्ति। रूपं व्यज्यते, रूपम् अभिव्यज्यते, रूपं प्रतीयते, कदाचित् रूपं न प्रतीयते। तस्य रूपस्य स्थानभेदो अस्ति, रूपस्य अवस्थाभेदो अस्ति। कदाचित् प्रतीयमानरूपं, कदाचित् अप्रतीयमानरूपं। अप्रतीयमानम् इत्युक्ते रूपरहितम्, अव्यक्तम् अभूत्, अनभिव्यक्तम् अभूत्। तथा चैतन्यं कदाचित् अभिव्यज्यते, कदाचित् सन्मात्रेण तिष्ठति, चैतन्येन विना इति वक्तुं शक्यते। चैतन्येन विना सन्मात्रमस्ति, चैतन्यम् अव्यक्तं भवति। चैतन्यस्य अव्यक्तव्यक्त इति अवस्थाद्वयं नास्ति। चैतन्यस्य अवस्थाद्वयं नास्ति। चैतन्यं तु स्वरूपत्वात् सदा एकरूपमेव, तस्य अवस्थाभेदो नास्ति। तथैव सद्रूपस्यापि भवति किं? कदाचिदस्ति, कदाचित् नास्ति। सद्रूपमपि अवस्थागतो न भवति, तस्य अवस्थात्वं नास्ति, तत् स्वरूपमेव। चैतन्यमपि स्वरूपमेव, अंशत्वं नास्ति, क्रमो नास्ति। अंशत्वं नास्ति, क्रमरूपेण न स्तः, क्रमात् न भवति, एकदेशो न भवति।
सदा एकरूपेण तिष्ठति, तत् स्वरूपमुच्यते। अंशभेदो नास्ति, अवस्थाभेदोऽपि नास्ति। अवस्था गतश्चेत् एकस्याम् अवस्थायाम् अस्ति, अन्यावस्थायां न भवति। चैतन्यम् आत्मनः अवस्था भवति किम्? आत्मा यदा एकस्याम् अवस्थायां तिष्ठति तदा चैतन्यरूपो भवति, अन्यावस्थायां चैतन्यं विहाय तिष्ठति, तथा न भवति। चैतन्यम् आत्मनः अवस्था न भवति। तथा सद्रूपमपि आत्मनः अवस्था किम्? आत्मा अधुना सद्रूप अवस्थायाम् अस्ति, अनन्तरं कदाचित् सद्रूप अवस्थां त्यक्त्वा तिष्ठति। सद्रूपं त्यजति चेत् अस्तित्वमेव नास्ति। तथा भवति किं? न। अस्तित्वं तु स्वरूपं, तस्य अवस्थारूपं न भवति, एकदेशोऽपि न भवति, क्रमोऽपि न भवति, सदा तेनैव रूपेण तिष्ठति। सदा सद्रूपमस्ति, सदा चिद्रूपमस्ति। तर्हि सदा सद्रूपमस्ति, सदा चिद्रूपमस्ति, उभयोः भेदः कथम् अवगन्तुं शक्यते? नास्ति भेदः। अत एव उच्यते एकत्वमेव। तर्हि आनन्दो नाम अस्तित्वमेव आनन्दस्य, आनन्द एव अस्तित्वं, चैतन्यमेव आनन्दः। एवं शब्दमात्रभेदः। आनन्दः परिच्छेदस्य निषेधाय आनन्दः उच्यते। तत्र स्वरूपे भेदो नास्ति। तर्हि शब्दप्रयोगः कस्यचित् अपवादाय भेदो अस्ति, अध्यारोपित अंशस्य अपवादाय। जडत्व अपवादाय चैतन्यमुच्यते, परिच्छेदस्य अपवादाय आनन्दः इति अनन्तः उच्यते। दुःखः परिच्छिन्नो भवति, दुःखं परिच्छिन्नं। क्लेशः कुत्र? यत्र परिच्छेदो भवति तत्र क्लेशो भवति। परमात्मा आनन्दः इत्युक्ते दुःखरहितः, परिच्छेदरहितः, अनन्तः। अनन्तत्वमेव आनन्दत्वं। परिच्छेदो नास्ति, क्लेशो नास्ति, दुःखं नास्ति। चैतन्यं किम् इत्युक्ते चैतन्यशब्द। तर्हि सत् चित् आनन्दयोः त्रयाणाम् एकत्वे त्रिशब्दप्रयोगः किमर्थः? शब्दत्रयप्रयोगः किमर्थः? यदि त्रयाणाम् एकत्वे सति शब्दत्रयस्य प्रयोगः किमर्थः? एकेनैव शब्देनैव वक्तव्यमा सूचितव्यमासीत्, एकेनैव शब्देन वक्तव्यमासीत्। किमर्थं शब्दत्रयप्रयोगः इत्युक्ते एकैकशब्दः तत्र स्वरूपे भेदं नोपदिशति, किन्तु तत् यम् अपवदति तद् अपवादभेदं सूचयति। यद् अपवदति तत् अपवदनीय अपोद्यपदार्थे भेदं सूचयति, अपोद्यगुणस्य भेदं सूचयति। सन्मात्रं तस्य अभावं निषेधति, तस्य अभावं निषेधति, अथवा तस्य परिच्छिन्न सत्तां निषेधति, तस्य सत्यायाः परिच्छेदं निषेधति। अत एव अभावं निषेधति। अभावं निषेधति सत् इति शब्दः, सच्छब्दः। चिच्शब्दः जडत्वं निषेधति। आनन्दशब्दः परिच्छिन्नं परिच्छेदं दुःखं निषेधति। किन्तु निषेध्य अंशे भेदः, किन्तु स्वरूपे भेदो नास्ति। यदेव सत्तु तदेव चित्तु, यदेव सच्चित् तदेव आनन्दः। तयोः एकदेशत्वं वा परस्परसम्बन्धो नास्ति। परस्परसम्बन्धः इति कथनाय आदौ केनचित् अंशेन भेदो भवेत्, केनचिदपि अंशेन भेदो नास्ति, केनचिदपि अंशेन भेदो नास्ति। यदेव सत्तु तदेव चित्तु, यदेव सच्चित्तु तदेव आनन्दः, यदेव आनन्दः सदैव सत्। तत्र निषेध्य अंशे भेदः, किन्तु स्वरूपे भेदो नास्ति। ಈ ಪಾಯಿಂಟ್ ಹೇಳಿದ್ದೀವಾ? ಕನ್ನಡದಲ್ಲಿ ಹೇಳಿರ್ಬೋದು, ಹೇಳಲಿಲ್ಲವಾ? ಪರವಾಗಿಲ್ಲ, ಯಾಕಂದರೆ ಹೇಳಿದೆ ಅಂದ್ಕೊಳ್ತಾನೆ ಬಿಟ್ಟು ಬಿಡ್ತೀನಿ, ಎಲ್ಲೋ ಒಂದು ಕಡೆ ಬರ್ತದೆ, ಪರವಾಗಿಲ್ಲ. सत् अभाव निषेधः, मरण निषेधः। मरण इत्युक्ते अभावः, अभावस्य निषेधः।
तस्य अभावत्वं चिन्तितुमपि न शक्यते। कदाचिदस्ति कदाचिन्नास्ति इति तस्य लोपः तस्य अभावः कदाचिदपि चिन्तितुं न शक्यते। ಅಂದರೆ ಸರ್ವಚಿಂತನೆಷು ಸರ್ವವೃತ್ತಿಷು ಸರ್ವ ಅನುಭವೇಷು ಅಸ್ತಿತ್ವಂ ಅನುಗತಂ ಭವತಿ. ಸರ್ವ ಅನುಭವೇಷು ಅಸ್ತಿತ್ವಂ ಅನುಗತಂ. ಅನುಗತಂ ಇತ್ಯುಕ್ತೆ ಅಂಡರ್ಲೈನ್. ಸರ್ವಾನುಭವೇಷು ಅಸ್ತಿತ್ವಂ ಅಸ್ತಿ. ಅಸ್ತಿತ್ವಂ ವಿನಾ ಅನುಭವ ಏವ ನಾಸ್ತಿ, ಚಿಂತನಮೇವ ನಾಸ್ತಿ. ಸರ್ವಚಿಂತನೆಷು ಸರ್ವವಿಚಾರೇಷು ಸರ್ವಪ್ರತ್ಯಯೇಷು ಅನುಗತೋ ಭವತಿ. ಚೈತನ್ಯಮಪಿ ತಥೈವ. ಸರ್ವಾನುಭವೇಷು ಸರ್ವ ಅಸ್ತಿತ್ವೇಷು ಅನುಗತಮೇವ ಭವತಿ ಚಿತ್. ಚಿದನುಗತಂ ನ ಕಿಂಚಿದಸ್ತಿ. ಚೈತನ್ಯ ಅನನುಗತಂ ಇತ್ಯುಕ್ತೆ ಚೈತನ್ಯ ಸಂಬಂಧರಹಿತಂ ನ ಕಿಂಚಿದಸ್ತಿ. ಚೈತನ್ಯ ಸಂಬಂಧರಹಿತಂ ಚೈತನ್ಯ ಅನನುಗತಂ ನ ಕಿಂಚಿದಸ್ತಿ. ಆನಂದ ಅನನುಗತಂ ನ ಕಿಂಚಿದಸ್ತಿ. ಸರ್ವಮಪಿ ಆನಂದಸ್ಯ ಅಂತರ್ಭೂತಮೇವ. ಆನಂದಸ್ಯ ಅಂತರ್ಭೂತಮೇವ. ಆನಂದಾತ್ ಪೃಥಕ್ ನಾಸ್ತಿ ಕಿಂಚಿದಪಿ. ಆನಂದಮಿತ್ಯುಕ್ತೆ ಅಖಂಡಂ ಸರ್ವವ್ಯಾಪಕಂ. ಸರ್ವವ್ಯಾಪಕಾತ್ ಬಾಹ್ಯನ್ನ ಕಿಂಚಿತ್ ತಿಷ್ಟತಿ. ಸರ್ವವ್ಯಾಪಕಮಿತ್ಯುಕ್ತೆ ಅಖಂಡಂ ಅದ್ವಿತೀಯಮಿತ್ಯುಕ್ತೆ ಸರ್ವಂ ಆತ್ಮನ್ಯೇವ ಅಂತರ್ಭಾವಯತಿ. ಯದ್ಯದುಚ್ಯತೆ ತದ್ ಆತ್ಮನ್ಯೇವ ಅಂತರ್ಭವತಿ. ಆತ್ಮನಃ ಸಕಾಶಾತ್ ಪೃಥಕ್ ನ ತಿಷ್ಟತಿ. ಆತ್ಮತಃ ಬಾಹ್ಯನ್ನ ತಿಷ್ಟತಿ. ತತ್ ಸರ್ವವ್ಯಾಪಕಂ ಅಖಂಡಂ ಅನಂತಮುಚ್ಯತೆ. ಅಖಂಡೇ ಕಿಂ ಭವತಿ? ಸರ್ವಂ ತತ್ರ ಅಂತರ್ಭವತಿ, ಪೂರ್ಣತ್ವಂ ಭವತಿ. ಸರ್ವಂ ತಸ್ಮಿನ್ನೇವ ಅಂತರ್ಭವತಿ ಇತ್ಯುಕ್ತೆ ತತ್ರ ನ್ಯೂನತಾ ನಾಸ್ತಿ. ನ್ಯೂನತಾ ನಾಸ್ತಿ, ಪೂರ್ಣತ್ವಮಸ್ತಿ. ತತ್ ಪೂರ್ಣತ್ವಮೇವ ಆನಂದಃ. ಪೂರ್ಣಂ ಪೂರ್ಣಮಿತ್ಯುಕ್ತೆ ಪೂರ್ಣಶಬ್ದೇ ಶ್ರುತೆ, ಪೂರ್ಣ ಇತಿ ಶಬ್ದೇ ಶ್ರುತೆ ಸತಿ ಮನಸ್ಸಿ ಕ್ಲೇಶಃ ನ್ಯೂನತಾ ಯಾವುದೋ ಕೊರತೆ ಕುಂದು ಸರ್ವಂ ನಶ್ಯತಿ. ಕೇವಲಂ ಪೂರ್ಣಂ ಭವತಿ. ತತ್ರ ಯತ್ಕಿಂಚಿದಪಿ ನ್ಯೂನತಾ ನ ದೃಶ್ಯತೆ. ಸರ್ವವಿಧ ನ್ಯೂನತ್ವ ಅಭಾವಃ ಇದು ಪೂರ್ಣತ್ವಂ. ತತ್ ಪೂರ್ಣತ್ವಮೇವ ಆನಂದಃ. ಚೈತನ್ಯಂ ಜಡತ್ವಂ ನಿಷೇಧತಿ, ಸನ್ಮಾತ್ರಂ ಅಭಾವಂ ನಿಷೇಧತಿ. ಏಕದೇಶ ಅಭಾವಂ ವಾ ಸರ್ವವಿಧ ಅಭಾವಂ ವಾ. ಏತೆ ಮನ್ಯಂತೆ ಓ ಬ್ರಹ್ಮ ಬ್ರಹ್ಮ ಇತಿ ನಿರ್ಗುಣಂ ಬ್ರಹ್ಮ ಇತಿ ಕಥಯನ್ te ಶೂನ್ಯವಾದಿನಃ ಅದ್ವೈತಿನಃ ಇತಿ ವದಂತಿ. ಏತೆ ದ್ವೈತಿನಃ ನಿಂದಂತಿ, ಉಪಾಲಂಬಂತೆ ನಿಂದಂತಿ ಅದ್ವೈತಿನಃ. ಕಿಮ್ಮಿತಿ ಏತೆ ಶೂನ್ಯವಾದಿನಃ ಬ್ರಹ್ಮ ನಿರ್ಗುಣಂ ಮನ್ಯಂತೆ. ನಿರ್ಗುಣ ಇತ್ಯುಕ್ತೆ ಸಾಪೇಕ್ಷತಾ ನಾಸ್ತಿ ಇತ್ಯೇವ ಉಚ್ಯತೆ. ಸಾಪೇಕ್ಷ ಸತ್ವಂ ನಾಸ್ತಿ. ಸಾಪೇಕ್ಷ ಚಿತ್ವಂ ಸಾಪೇಕ್ಷ ಪೂರ್ಣತ್ವಂ. ಸತ್ತು ಚಿತ್ತು ಪೂರ್ಣತಾ. ಏತಯೋಃ ತ್ರಯೋಃ ಗುಣತ್ವಂ ನಾಸ್ತಿ. ಕುತ ಇತಿ ಚೇತ್, ನಾವು ಗುಣಗಳಲ್ಲ ಎಂದು ಏಕೆ ಹೇಳಿದ್ದೇವೆ ಅಂದರೆ ಯತ್ ಸದು ತದೇವ ಚಿತ್. ಯಾವತ್ ಸದಸ್ತಿ ತಾವತ್ ಚಿತ್. ते अंशभेदो नास्ति, अवस्थाभेदो न भवति. अंशभेदो नास्ति, अवस्थाभेदो न भवति. अतएव सद्विहाय चिन्नास्ति, चिद्विहाय सन्नास्ति. सत् चित् विहाय आनंदोपि नास्ति. तस्य एकत्व अखंडत्व एकत्व अविभाज्यत्व अंगत्वं नास्ति, अंशत्वं नास्ति, अवस्थात्वं नास्ति. निर्गुणम् अंदरे अर्थवेनेंदरे अंगत्वं नास्ति, अवस्थात्वं नास्ति, क्रमो नास्ति, अंशो नास्ति, अंशी भावो नास्ति, अंग भावो नास्ति. एकदेश सर्वदेश भेदो नास्ति. एकदेशः सर्वदेशः भेदो नास्ति. अल्पः अधिकः अंगः पूर्णः भेदो नास्ति. तदैव उच्यते निर्गुणम् इति. निर्गुणमित्य शून्यमिति. निर्गुण शून्ययोर् भेदो अस्ति. ನಿರ್ಗುಣಮಿತ್ಯ ಶೂನ್ಯಮಿತಿ ನಾರ್ಥಃ. ಓ ಸಮಯ ಆಯ್ತಲ್ಲ? ಅಲ್ಲ, ಒಂದು ನಿಮಿಷ ಇದೆ. ನಿರ್ಗುಣ ಎನ್ನುವುದು ಅತ್ಯಂತ ಸೂಕ್ಷ್ಮ ವಿಷಯ, ಸಮ್ಯಕ್ ಅವಗಂತವ್ಯ. ಆದೌ ಅಸ್ಮಜ್ಜನೈಃ ಏವ ಸೂಕ್ಷ್ಮತಯ ವಿಚಾರ್ಯ ಅವಗಂತವ್ಯ. ಅನ್ಯದರ್ಶನಾನಾಂ ದ್ವೈತ ವಿಶಿಷ್ಟಾದ್ವೈತಿನಾಂ ಪಕ್ಷಂ ಆನೀಯ ತುಲಯಿತವ್ಯ.
तुलना किमर्था इत्युक्ते अस्मत्पक्षस्य स्पष्टतया अवगमाय न तु तेषां खण्डनाय। अस्माकम् अवगमस्य स्पष्टतायै एवं विचारः तुलनापि कर्तव्या। ते शून्यं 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 नाम किम्? शून्ये अस्तित्वमस्ति किम्? शून्ये चैतन्यमस्ति किम्? शून्ये अखण्डता अस्ति किम्? वयं ब्रह्म इत्युक्ते पूर्णमित्युक्ते सर्वम् आत्मनि अन्तर्भावयति। आत्मनि सर्वम् अन्तर्भावयति, नथिङ्ग् इस् औट्सैड् इट् तथा उच्यते। शून्यं तथा भवति किं? सर्वम् आत्मनि अन्तर्भावयति किं? शून्ये सर्वम् शून्यं स्वयमेव नास्ति, कथम् अन्तर्भावयति? शून्यं तु स्वयमेव नास्ति। यो स्वयं नास्ति, शून्ये जगदन्तर्भवति किम्? अस्मत् निर्गुणे सर्वेपि गुणाः अन्तर्भवन्ति। कुतः? पूर्णत्वात्। परमात्मा पूर्णः, पूर्णे न किञ्चित्, पूर्णात् बहिः न किञ्चित् तिष्ठति, सर्वम् आत्मनि अन्तर्भवति। अत एव यदेव अस्ति, यथा अस्ति, येन केनापि रूपेण यथा कथञ्चिदस्ति, तत् सर्वं ब्रह्मणि अन्तर्भवति। तत् ब्रह्मणः सकाशात् पृथक् न किञ्चित् तिष्ठति। एकदेशत्वं नास्ति, अवस्थात्वं नास्ति, सर्वम् आत्मनि विलीनाति, सर्वम् आत्मन्येव अन्तर्भावयति। अत एव पूर्णत्वम् उच्यते। शून्यं कथं भवति? शून्यं तु जगद्यत्र नास्ति तत् शून्यम् उच्यते। वयं तु जगन्नास्ति इति न वदामः, जगत् आत्मनि अन्तर्भाव्य जगत् आत्मानं न स्पृशति इत्येव वदामः। जगत् आत्मन्येव भवति, जगत् आत्मनि भवति, आत्मा जगद् विहाय भवति। एवं पश्य, भेदं पश्य। जगत् आत्मनि भवति, जगत् आत्मविहाय न तिष्ठति। जगत् परमात्मानं विहाय न तिष्ठति, किन्तु परमात्मा जगतः अतीत्य जगता असंस्पृष्टः तिष्ठति। जगतः स्पर्शो न भवति तेन, किन्तु तिष्ठति। अनेन किं भवति? जगत् आत्मन्यन्तर्भवति, आत्मा तु जगति न अन्तर्भवति। आत्मा जगत्तोपि व्यापकः भवति, स्वतन्त्रो भवति। परमात्मा स्वतन्त्रतो भवति, जगत्तु परमात्मन्येव अधीनं भवति। परमात्माधीनं परमात्मन्येव भवति, परमात्मा तु स्वतन्त्रं भवति। यथा परमात्मा स्वतन्त्रः, जगत् परमात्माधीनः इति। एवं जगत् परमात्मन्येव भवति, परमात्मा तु जगन्मात्रं न भवति, जगतोपि व्यापको भवति, जगತ್ತೋಪಿ ವ್ಯಾಪಕೋ ಭವತಿ. ಏವಂ ಟೈಮ್ ಆಯ್ತಪ್ಪ, ಮಿಕ್ಕದ ನಂತರ ಹೇಳೋಣ. ಅಂದರೆ ಈ ಗುಣಕ್ಕೆ ನಿರ್ಗುಣಕ್ಕೆ ಏನು ವ್ಯತ್ಯಾಸ ಇದು ಹೇಳಿ ಇನ್ನು ಪಾಯಿಂಟ್ ಅದ ಹಾಗೆ ಇದೆ. ಉಪಾದಾನ ಕಾರಣಂ ಕಥಂ? ಉಪಾದಾನ ಕಾರಣಮಪಿ ತಥೈವ ಆತ್ಮನ್ಯೇವ ಭವತಿ, ಕಿಂತು ಆತ್ಮ ಸ್ವಯಂ ತೇನ ನ ಸಂಸೃಜ್ಯತೆ. ಇದಕ್ಕೆ ದೃಷ್ಟಿಭೇದ ಬೇಕಾಗ್ತದೆ, ವ್ಯಾವಹಾರಿಕ ದೃಷ್ಟಿ, ಪಾರಮಾರ್ಥಿಕ ದೃಷ್ಟಿ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ.